श्री श्रीगणपती शारदा गुरुभ्यो नमः श्रोत्रि अष्टावक्र गीतया मूर श्लोक श्लोकपठनके स्वागत अथ तृतीयोऽध्यायः अष्टावक्र उवाच अविनाशिनमात्मानमेकं विग्नायतत्वतः तवात्मज्ञानस्य धीरस्य कथमर्थार्जने रतिः आत्माज्ञानादहो प्रीतिर्विषयभ्रमगोचरे शुक्तेरज्ञानतो लोभो यथा रजतविभ्रमे विश्वम् स्फुरति यत्रेदम् तरङ्गा सागरे सोऽहमस्मेति विज्ञाय किं दीन इव धावसि श्रुत्वापि शुद्धचैतन्यमात्मानमतिसुन्दरम् उपस्थेत्यन्तसंसक्तो मालिन्यमधिगच्छति सर्वभूतेषु चात्मानम् सर्वभूतानि चात्मनि मुनेर्जानत आश्चर्यं मम त्वमनुवर्तते आस्थितः परमाद्वैतं मोक्षार्थेऽपि व्यवस्था थेता हा आचरियम कामावशोगो विकलह केलिशिक्षया उद्भोतम नान दुरमित्र मावधार्याति दुरबला कालमन्तमनुश्रितः इह मुत्रविरक्तस्य नित्या नित्यविवेकिनः आश्चर्यम् मोक्षकामस्य मोक्षादेव विभीषिका धीरस्तु भोज्यमानोऽपि पीड्यमानोऽपि पी सर्वदा आत्मानं केवलं पश्यन् न तुष्यति न कुप्यति चेष्टमानम् शरीरम् स्वम् पश्यत्यन्यशरीरवत् संस्तवे चापि निन्दायाम् कथम् क्षुभ्येत् महाशयः मायामात्रमिदम् विश्वम् पश्यन् विगतकौतुकः अपि सन्निहिते मृत्यो कथम् द्रस्यति धीरधीः निःस्पृहम् मानसंयस्य नैराश्येऽपि महात्मनः तस्यात्मज्ञानतृप्तस्य तुलनाकेन जायते जानानो दृश्यमेतन्न किञ्चन इदम् ग्राह्यमिदं त्याज्यम् स किं पश्यति धीरधीः अन्तस्त्यक्तकषायस्य निर्द्वन्द्वस्य निराशिषः यदृ నమస్తే శారదే దేవి కాశ్మీర పురవాసిని మహం ప్రాథయే నిత్యం విద్యాదానం చేహి మే